हरिहरनन्दन सुप्रजशास्त्रः भविष्यत्युगयं रवेः। उत्तिष्ठ शार्दूलवाहना कर्तव्यं धर्मरक्षणम्। हरिहरनन्दन सुप्रजशास्त्रः भविष्यत्युगयं रवेः। उत्तिष्ठ शार्दूलवाहना कर्तव्यं धर्मरक्षणम्। उत्तिष्ठोत्तिष्ठ मणिकण्ठ उत्तिष्ठ गजराध्वजा उत्तिष्ठ पुष्कलाकान्ता त्रैलोक्यं मङ्गलं कुरु। उत्तिष्ठोत्तिष्ठ मणिकण्ठ उत्तिष्ठ गजराध्वजा उत्तिष्ठ पुष्कलाकान्ता त्रैलोक्यं मङ्गलं कुरु। पन्नादिगाननिरताखिललोकपाला हास्यामकोमलतनो निखिलागमज्ञ इन्द्रादिदेव परिवन्दित पादपद्मा स्वामिन् प्रभो श्री अय्यप्प सुप्रभातम्। पन्नादिगाननिरताखिललोकपाला हास्यामकोमलतनो निखिलागमज्ञ इन्द्रादिदेव परिवन्दित पादपद्मा स्वामिन् प्रभो श्री अय्यप्प सुप्रभातम्। ईशान विष्णु कमलासन पूजतार्य उत्तुङ्गरत्न मकुटोत्तमलोकदायम् भूत्वादिलोकगत सर्वजनैः प्रपूज्य स्वामिन् प्रभो श्री अय्यप्प सुप्रभातम्। ऋष्यादिसिद्ध गणपूजित पादपीठ रूकारमन्त्रघटितैर्मनुविस्कुतार्य लक्ष्मी प्रधान निरताखिल लोकवन्द्य स्वामिन् प्रभो श्री अय्यप्प सुप्रभातम्। लावण्यपूर्णसुतनो निखिलार्थदायिन् एलालवङ्गघनसार विलीपिताङ्ग ऐश्वर्यदायक विभो परमेश सूनो स्वामिन् प्रभो श्री अय्यप्प सुप्रभातम्। ओङ्काररूप नटरक्षणबद्ध दीक्षा औन्नत्यदायक गणेश गुहारि सेव्या अम्भोज बिल्व तुलसीदल पूज्यमाना स्वामिन् प्रभो श्री अय्यप्प सुप्रभातम्। हस्तोकपुण्यफलदायक झारुमूर्ते कर्पूरदीप परिशोभित भूप्रदेश खट्वाङ्ग खड्ग शृणिपाश गधारिदारिन् स्वामिन् प्रभो श्री अय्यप्प सुप्रभातम्। गन्धर्व किन्नर सुगीत गुणाभिरामा गन्धाधिनाथ सहितं परिपूज्यमाना इन्द्रादिवर्ण घटिताक्षरयन्त्रमूर्ते स्वामिन् प्रभो श्री अय्यप्प सुप्रभातम्। चन्द्रार्ककोटि सहजोत्पलदामहस्त क्षत्रीकृताखिल यशो वरदान दक्ष जाम्बूनदाभरणधारक पुण्यमूर्ते स्वामिन् प्रभो श्री अय्यप्प सुप्रभातम्। झण्डास्य भाग्यनिनदैः परिपुष्यमाना ज्ञानोपदेशकर ज्ञानमहानिधे त्वम् टङ्कार नृत्त विभवायुघटङ्गपाणे स्वामिन् प्रभो श्री अय्यप्प सुप्रभातम्। टाकार मन्त्र। यन्त्रघटितोत्तमयन्त्रवासिन् दह्यादिसत्फलरसैरभिषिक्तदेहा ढङ्कादिवाद्यकुशवैः परिणीयमाना स्वामिन् प्रभो श्री अय्यप्प सुप्रभातम्। नाकारमन्त्रघटिताखिल यन्त्रसंस्था ताराधिपादिसुरवर्य सुपूज्यमाना स्थाणु सभापति सुकाण्डवतुष्टदेहा स्वामिन् प्रभो श्री अय्यप्प सुप्रभातम्। दध्यन्न भक्ष परमान्न गुणान्न तृक्का धात्री वनादिगिरिवर्य निवास तुष्टा नागेन्द्रहार नवकुण्डल शोभिताङ्गा स्वामिन् प्रभो श्री अय्यप्प सुप्रभातम्। पारायणादिफलदायक पापहारिन् पालक्प्रदेश घृतभस्म मनोज्ञभूषा बालादिवृद्ध जनपूजित पादयुग्मा स्वामिन् प्रभो श्री अय्यप्प सुप्रभातम्। भक्तेष्टदान निरताखिल भाग्यदाता मन्वादिपूजित महाजनमाननीय यज्ञादिपूजित यशस्कर योगि वर्य स्वामिन् प्रभो श्री अय्यप्प सुप्रभातम्। रम्भादिदेव वनिताकृत नाट्यतुष्टा लावण्यपूर्ण ललनाजनलास्यमाना वन्दित्रयार्तरजनीश कुमार वन्द्या स्वामिन् प्रभो श्री अय्यप्प सुप्रभातम्। शार्दूलवाहन शिवात्मज शोकहारिन् षट्पूर्णमध्य निलयामरलोकवासिन् सर्वाधिनायक सुरासुर सेव्यमान स्वामिन् प्रभो श्री अय्यप्प सुप्रभातम्। फालास्यनाथ सुखहेम विभूषिताङ्ग साङ्ख्यादिसङ्ख्युत जनैः क्षमया प्रपूज्य क्षेमादि सर्वफलदायक वेदवेद्या स्वामिन् प्रभो श्री अय्यप्प सुप्रभातम्। फालास्यनाथ सुतहेम विभूषिताङ्ग क्षान्त्यादि संयुत जनैः क्षमया प्रपूज्य क्षेमादि सर्वफलदायक वेदवेद्या स्वामिन् प्रभो श्री अय्यप्प सुप्रभातम्। श्रीपूर्णपुष्कलाकान्त स्वामिन् हरिहरात्मज त्रैलोक्यमङ्गलार्थाय तव सुप्रभातं प्रभो। श्रीपूर्णपुष्कलाकान्त स्वामिन् हरिहरात्मज त्रैलोक्यमङ्गलार्थाय तव सुप्रभातं प्रभो। वन्दनं पाण्ड्यबालाय धर्मशास्त्रे महात्मने श्रीपूर्णपुष्कला देवी सहितास्तु तव सुप्रभातम्। वन्दनं पाण्ड्यबालाय धर्मशास्त्रे महात्मने श्रीपूर्णपुष्कला देवी सहितास्तु तव सुप्रभातम्। हरिहरनन्दन सुप्रजशास्त्रः।